हरि ओम गंगे च मने च गोदावरी सरस्वती नर्मदे सिन्धु क्रोध गंगा प्रवाह एतानि पुण्यतीर्थानि आरत्रिककालबन्धम ओम विष्णुर्विष्णुर्विष्णु अद्य पुण्यानि फाल्गुन कृष्ण सप्तम्याष्टमी युक्तेन सुभदे विशाखावृश्चिके श्रीचन्द्रमास्यर्के च कुम्भके महाराष्ट्रास्मिन् अकोलायं गोरगोगाममञ्जुके सचिनालयमाश्रित्य कनकेशबुद्धेशयु गौतम गोत्रकैलास सुलोचना सुपोषक दुर्गा प्रसादमासाद्य कनकेश्वर कृपया करिष्यहमभिषेक चारित्रिकमपि च सर्वजनहिताय वै कल्याणमस्तु सर्वथा। कैलासलोचना दुर्गा अञ्जलि निर्गतकुसुमं भगवत् सुप्रसादत दस्तु विश्वसुगन्धिनि जगन्नाथश्च गुरुश्च हरिहरात्मको गुरु श्यामा सुन्दररूपेण विश्वम्भरेश्वर गुरु जय दाशरथि नारायणादयश्च पितर ईशान श्रीकराभ्यं च माधव वंशदा प्रिया कृष्ण कैलास वैद्याः गोपी वासु सुपितर विघ्नेश्वर नरसिंहो श्रीराम भीमसेनदा भरद्वाजीय गोत्रेण आत्रंस पितरो सदा राधा वैदेयति पूज्यो वनमालिश्च मुक्तया श्रीगणेशमतिभ्यं च वैद्य सुवर्ण अतिप्रिया भरत कृष्ण भीमेश्च अर्जुन मधु त्रिलोचना सुना पद्मावती कुन्तु शावासन्ति च चञ्चला जगन्नाथ सरस्वत्या ऋषिकेशो सुरमया रजनीकान्तपितृणा मस्तु वैकुण्ठवासिति पितृमित्रं ऋषिकेशो श्चाशोकमातुलस्य च वामाङ्गी ज्योतिमातुल्या श्चासु पिता सुपण्डितः शतपथी कुलोद्धर मस्तु मे कामनात्र भो दुर्गा दत्तां वया सर्वे श्यामस्तु मङ्गलं प्रभो गोरगाम्बेति सद्ग्रामे गोरखनाथ सज्जन किशोर राम रामाभ्यं ललितादिप्रियतमा सर्वेषामस्तु कल्याणमपत्यानामपि सदा सुखसौहार्द्रपूर्णेन चलतु जीवनं मधु भारतोत्कलमध्येन महाराष्ट्रेण जगति विश्वस्यापि कल्याणकामिहं कृतपूजनम्। किशोर धर्मपत्न्यश्च द्रोणपुत्रा वधूतमा सन्मूर्धि दुहिताद्यश्री स्वस्थास्तु कामना मम मीना कश्यपगोत्रिया स्वस्थास्ति जीवने प्रभु करोतु सदने तस्य चिरवासश्च कामना। रामकृष्ण महाराज सन्तस्वरूपिणाग्रतो ममाद्य प्राप्तसत्सङ्गी स्वस्थात्मास्तु हि केवलं कल्याणं क्रियतां नित्यं ममेष्टकनकेश्वर प्रणतोऽस्मि बुधेशं च सर्वजनहिताय वै। नमस्ते महाविद्या प्रशान्तरञ्जिता पुत्र सुधंसुशेखरस्तु वै तेषां पितृपुरुषाणामाशिषधारिणास्तु च विद्याधनिश्चिरं पृथिव्यां। अमात्मा सम्मानरक्षकः। सर्वेषां अस्तु कल्याणं सर्वविधकल्याणं। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्रं पश्यन्तु। ॐ श्री ओं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। हरि ओम्। सन्ताकारं भुजगं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं सुहानं लक्ष्मीकान्तं कमलनयनं ज्योतिर्विधानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं निराचरणनिवासं च परमात्मने बलभद्रनाथाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे। हे नाथ नारायण वासुदेव, हे नाथ नारायण वासुदेव, हे नाथ नारायण। त्वमेव माता त्वमेव, त्वमेव बन्धुः त्वमेव, त्वमेव विद्यागुरुं त्वमेव, त्वमेव सर्वं मम देव देव। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुर्भाग्यं। लोकनृसिंहाय नमो नमः। सर्वेभ्यो देवेभ्यो नमो नमः। सर्वेभ्यो ऋषिभ्यो नमो नमः। सर्वेभ्यो पितृपुरुषेभ्यो नमो नमः। सर्वेषां मङ्गलं भवतु, सर्वे सुखेन तिष्ठन्तु, कोऽपि क्षुधार्ततृषार्तो न भवतु, सर्वेषां मङ्गलं भवतु, सर्वे सन्भवन्तु। श्रीहरिनारायण नमो नमः। ॐ विश्वगर्भाय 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 नमो नमः। सर्वेषाम् उद्धारं प्रति भवतु, कोऽपि क्षुधार्ततृषार्तो न भवतु, सर्वेषां मङ्गलं भवतु। श्रीहरिनारायण श्रीकृष्ण गोविन्द हरे मुरारे। हे नाथ नारायण वसुदेव, हे नाथ नारायण वसुदेव। त्वमेव माता पिता त्वमेव, त्वमेव बन्धुसखा त्वमेव, त्वमेव विद्याद्रोणं त्वमेव, त्वमेव सर्वं मम देव देव। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभावितं। श्रीकृष्णाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे। हे नाथ नारायण वसुदेव, हे नाथ नारायण वसुदेव, हे नाथ नारायण।